सर्वकार्येषु सर्वदा। जयतु भारतम जयतु संस्कृतम एपी संस्कृत स्टडीज यूट्यूब चैनल को समस्त को स्वागतम। श्रद्धा छात्र छात्री माने आज हमने एक नूतन अध्याय अवतीर्ण होइछे। आज हमने एमएल संस्कृत फर्स्ट ईयर रे थिवा समस्त अनुच्छेदर पठन और प्रश्नोत्तर गोटी एपिसोड रे ही आलोचना करिवा, जहा तुमरो परीक्षा समय अत्यंत उपादेय हेबो बा आवश्यक ताकू परिपूर्ण करिवारे सहायक हेबो। आरंभ करिवा। प्रथम अनुच्छेद। एकदा कश्चित् राजा मृगयं कर्तुं वनं प्रविष्टः। अपराह्नं यावत् वने न किमपि सत्यम् आसादितवान्। विफलमनोरथः सन् यदा स प्रत्यावर्तते तदा मार्गे एकस्मात् वृक्षकोटरात् शुकशावकद्वयं प्राप्य स सन्तुष्टः। एकं शावकं कस्मैचित् आचार्य अन्यं कस्मैचित् व्याधाय च पोषणार्थं स दत्तवान्। एवं षण्मासाः व्यतीताः। ततः स शावकद्वयं द्रष्टुं गतवान्। आचार्य भवने पालितः शुकः गुरुकुलानुरूपं वचनानि अभ्यस्तवान्। सः अतिथिं दृष्ट्वा मधुरैः वचनैः स्वागतं निवेदितवान्। व्याधगृहे वर्धितः शुकः कटुभिः अपशब्दैः सम्बोधनं कृतवान्। एवं शुकयोः पृथक् व्यवहारेण नृपतिः विस्मयाविष्टः अभवत्। सुष्ठु वक्तुं शक्यते प्रभाव परिवेशस्य परिवारैः जायते। प्रश्नोत्तर। राजा किमर्थं कुत्र प्रविष्टः? राजा मृगयार्थं वनं प्रविष्टः। राजा कियन्तं कालं यावत् वने अभ्रमत्। राजा अपराह्नं यावत् वने अभ्रमत्। राजा शुकशावकद्वयं केन प्रकारेण प्राप्तवान्? यदा मृगयं कर्तुं वनं प्रविष्ट राजा अपराह्नं यावत् किमपि सत्यं न आसाद्य विफलमनोरथः सन् प्रत्यावर्तते तदा मार्गे एकस्मात् वृक्षकोटरात् शुकशावकद्वयं प्राप्तवान्। नृपतिः शुकशावकद्वयं नीत्वा किं कृतवान्? नृपतिः शुकशावकद्वयं नीत्वा एकं कस्मैचित् आचार्य अन्यं कस्मैचित् व्याधाय च पोषणार्थं दत्तवान्। कदा राजा शुकशावकद्वयं द्रष्टुं गतवान्? शुकशावकद्वयोः प्रदानात् परं यदा षण्मासाः व्यतीताः तदा राजा शुकशावकद्वयं द्रष्टुं गतवान्। आचार्य भवने शुकशावकः कीदृशं व्यवहारं प्रदर्शितवान्? आचार्य भवने शुकशावकः आगन्तुकम् अतिथिं दृष्ट्वा मधुरैः वचनैः गुरुकुलानुरूपं मधुरैः वचनैः स्वागतं निवेदितवान्। व्याधगृहे शुकशावकस्य व्यवहारः कीदृशः आसीत्? व्याधगृहे वर्धितः शुकशावक आगन्तुकम् अतिथिं दृष्ट्वा कटुभिः अपशब्दैः सम्बोधनं कृतवान्। राजा कथं विस्मयाविष्टः अभवत्? राजा शुकयोः पृथक् व्यवहारेण विस्मयाविष्टः अभवत्। शुकशावकद्वयस्य पृथक् व्यवहारस्य किं कारणम्? शुकशावकद्वयस्य पृथक् व्यवहारस्य कारणमस्ति परिवेशस्य भिन्नत्वं वा परिवेशस्य भिन्नता। अस्मात् विषयात् का नीतिशिक्षा लभ्यते? अस्मात् विषयात् इयं नीतिशिक्षा लभ्यते प्रभावः परिवेशस्य परिवारैः जायते। परवर्ती अनुच्छेद। एकदा किष्किन्धापतिः सुग्रीवः सीतान्वेषणाय स्वस्य सेनाप्रमुखान् 10 दिक्षु प्रेषितवान्। जाम्बवान् हनुमान् च दक्षिणस्यां दिशि प्रेषितौ। तौ गत्वा दृष्टवन्तौ च लङ्कापुरी बहुयोजनदूरे अस्ति। मध्ये विशालः सागरः अन्तरायः। कथं स सागरः लङ्घनीयः? हनुमान् एतेन प्रश्नेन हताशः जातः। तस्य स्वसामर्थ्यं प्रति विश्वासः न अभवत्। सः किं कर्तव्यमिति विचिन्त्य विमूढः आसीत्। अभिज्ञ जाम्बवान् हनुमतः पराक्रमं जानाति। जन्मकाले एव हनुमान् सूर्यं फलमिति मत्वा तद्ग्रहणाय आकाशम् उत्पतितः। देवैः सह अपि स एकाकी युद्धम् अकरोत्। एवं हनुमतः स्वपराक्रमस्मारकं वाक्यं जाम्बवान् अश्रावयत्। स्वपराक्रम
कथाश्रवणेन हनुमान् उद्बुद्धः अपरिमितेन विक्रमेण परमेण उत्साहेन च लङ्कामुद्दिश्य आकाशमुदपतत्। ततः लङ्कायाम् अशोकवनिकायां सीतां दृष्टवान्। अतः सुष्ठु वक्तुं शक्यते अंतर्हितं हि कस्तूरी स्वयं गन्धं न विन्दते। प्रश्नोत्तरालोचना। सुग्रीवः कान् किमर्थं प्रेषितवान्? सुग्रीवः स्वस्य सेनाप्रमुखान् सीतान्वेषणाय दशसु दिक्षु प्रेषितवान्। दक्षिणस्यां दिशि कौ प्रेषितौ? दक्षिणस्यां दिशि हनुमान् जाम्बवान् च प्रेषितौ। जाम्बवान् हनुमान् च कुत्र गत्वा किं दृष्टवन्तौ? जाम्बवान् हनुमान् च दक्षिणस्यां दिशि गत्वा इदं दृष्टवन्तौ यत् लङ्कापुरी बहुयोजन दूरे अस्ति, मध्ये विशालसागरः अन्तरायः। हनुमान् कथं हताशः जातः? हनुमान् लङ्कापुरी गमनार्थं सः अन्तरायरूपी सागरः कथं लङ्घनीय इति प्रश्नेन वा एतेन प्रश्नेन हनुमान् हताशः जातः। हनुमान् कथं विमूढ आसीत्? हनुमतः स्वसामर्थ्यं प्रति विश्वासः न आसीत्, अतः लङ्कापुरी गमनार्थं समुद्रलङ्घनार्थं चिन्तयित्वा वा विचिन्त्य विमूढ आसीत्। किं कर्तव्यमिति विचिन्त्य विमूढ आसीत्। कं फलमिति मत्वा हनुमान् आकाशम् उदपतत्। सूर्यं फलमिति मत्वा हनुमान् आकाशम् उदपतत्। जाम्बवान् हनुमतः कीदृशं पराक्रमं स्मारितवान्? जाम्बवान् हनुमतः इदं पराक्रमं स्मारितवान् यत् हनुमान् बाल्यकाले वा जन्मकाले एव सूर्यं फलमिति मत्वा तद्ग्रहणाय आकाशम् उत्पतितः देवैः सह अपि सः एकाकी युद्धम् अकरोत्। स्वपराक्रम कथां श्रुत्वा हनुमान् किम् अकरोत्? स्वपराक्रम कथां श्रुत्वा हनुमान् उद्बुद्धः सन् अपरिमितेन विक्रमेण परमेण उत्साहेन च लङ्कामुद्दिश्य आकाशम् उदपतत्। कः कुत्र सीतां दृष्टवान्? हनुमान् लङ्कायाम् अशोकवनिकायां सीतां दृष्टवान्। अत्र विषये का नीतिशिक्षा लभ्यते? अत्र विषये इयं नीतिशिक्षा लभ्यते अंतर्हितं हि कस्तूरी गन्धं स्वयं न विन्दते। परवर्ती अनुच्छेद। कस्मिंश्चित् ग्रामे एकः कृषकः आसीत्। तस्य गृहस्य अङ्गणे एकः मृद्घट्टः स्थापितः। एका अजा गृहाभ्यन्तरं प्रविश्य मृद्घट्टमध्ये निक्षिप्तं धान्यं खादितुं यत्नं कृतवती। दुर्भाग्यात् तस्याः शिरः कुम्भमध्ये लग्नम् अभवत्। तस्याः शिरः केनापि उपायेन न मुक्तं वा केनचित् मोचितं च। तत्र उपस्थितानां जनानां सर्वे उपायाः विफलाः जाताः। अनन्योपायाः सर्वे एकं शास्त्रज्ञं पण्डितम् आकारितवन्तः। स उष्ट्रमारुह्य तत्र सम्प्राप्तः। गृहाभ्यन्तरे उष्ट्रसमेतस्य तस्य प्रवेशः दुष्करः आसीत्। तस्य आदेशेन गृहस्य बाह्यभित्तिः भग्ना। ततः स गृहाङ्गणं गत्वा उष्ट्रात् अवततार। अजायाः शिरः मोचयितुं तेन प्रयासः कृतः। स्वस्य सर्वविधं साधनं विफलं दृष्ट्वा स क्रुद्धः सञ्जातः। खड्गम् आदाय अजायाः शिरच्छेदं कृतवान्। छिन्नं शिरः कुम्भमध्ये अतिष्ठत्। ततः कुम्भोऽपि भग्नीकृतः। एवम् अजायाः शिरः अन्ततः कुम्भमध्यात् मुक्तम् अभवत्। अतः सुष्ठु उक्तम् शस्त्रन्यधीत्यापि भवन्ति मूर्खाः यस्तु क्रियावान् पुरुषः सः विद्वान्। प्रश्नोत्तर आलोचना करिवा। कुत्र मृद्घट्टः स्थापितः? कस्मिंश्चित् ग्रामे एकस्य कृषकस्य गृहस्य अङ्गणे मृद्घट्टः स्थापितः। अजायाः शिरः कुत्र कथं लग्नम् अभवत्? यदा कस्मिंश्चित् ग्रामे कृषकस्य गृहस्य अङ्गणे स्थितस्य मृद्घट्टमध्ये निक्षिप्तं धान्यं खादितुं
एका अजा प्रविश्य यत्नं कृतवती तदा दुर्भाग्यात् तस्याः शिरः मृद्घट्टमध्ये लग्नम् अभवत्। कदा किमर्थं पण्डितः आहूतः। कुम्भमध्यात् अजायाः शिरोमोचनार्थं पण्डितः आहूतः। कम् आरुह्य पण्डितः सम्प्राप्तः। उष्ट्रम् आरुह्य पण्डितः सम्प्राप्तः। कथं पण्डितः गृहाङ्गणमध्यं प्रविष्टः। कथं पण्डितः गृहाङ्गणमध्यं प्रविष्टः। यदा कृषकस्य गृहाभ्यन्तरं प्रवेशम् उष्ट्रसमेतस्य पण्डितस्य प्रवेशः दुष्कर आसीत् तदा तस्य आदेशेन कृषकस्य बाह्यभित्तिः भग्ना, गृहस्य बाह्यभित्तिः भग्ना। ततः परम् उष्ट्रोपरि उपविश्य पण्डितः गृहाङ्गणं मध्यं प्रविष्टः। पण्डितः कथं क्रुद्धः सञ्जातः। स्वस्य सर्वविधं साधनं विफलं दृष्ट्वा अजायाः शिरोमोचनार्थं कुम्भमध्यात् अजायाः शिरोमोचनार्थं स्वस्य सर्वविधं साधनं विफलं दृष्ट्वा पण्डितः क्रुद्धः सञ्जातः। अजायाः शिरोमोचनार्थं सः किं कृतवान्। अजायाः शिरोमोचनार्थं सः एकं खड्गम् आदाय अजायाः शिरच्छेदं कृतवान्। केन अजायाः शिरच्छेदः कृतः। पण्डितेन खड्गेन अजायाः शिरच्छेदः कृतः। छिन्नम् अजाशिरः कथं मुक्तम् अभवत्। यदा एकं खड्गम् आदाय पण्डितः अजायाः शिरच्छेदं कृतवान् ततः अजायाः शिरः कुम्भमध्ये लग्नम् अभवत्। ततः परं पण्डितेन खड्गेन यदा कुम्भोऽपि भग्नीकृतः ततः छिन्नम् अजाशिरः कुम्भमध्यात् मुक्तम् अभवत्। अत्र का नीतिशिक्षा लभ्यते। अत्र इयं नीतिशिक्षा लभ्यते शास्त्राण्यधीत्यापि भवन्ति मूर्खा जस्तु क्रियावान् सः विद्वान्। परवर्ती अनुच्छेद। एकदा काचित् महिला वस्त्रप्रक्षालनार्थं नदीतीरं गता स्वस्य शिशुं पुत्रं समीपे स्थापयित्वा प्रक्षालनकार्ये व्यापृता अभवत्। नदीतटे वटतरोः अधः कश्चित् जोगी मुद्रितलोचनः ध्यानमग्नः उपविष्टः। बालकः क्रीडन् जलमध्यं प्रविष्टः नदीप्रवाहे पतितः च। जलधारया प्रवाहितः शिशु मरणोन्मुखः आसीत्। जीवनरक्षार्थं माता अर्थस्वरेण जीवय जीवय इति उच्चैः शब्दं कृतवती। अनेन शब्देन जोगिनः ध्यानभङ्गः जातः। स तत्र निश्चलः ध्यानमग्नः भवति चेत् शिशुः मृत्युमुखे पतिष्यति। शिशुरक्षार्थं ध्यानभङ्गं करोति चेत् तस्य तपस्याभङ्गः भविष्यति। एवं स द्विधाग्रस्तः अभवत्। स्वार्थं साधयेत् परार्थे जीवनं वा पातयेत्। अन्ततः गत्वा सः नदीमध्यं प्रविश्य शिशुम् उद्धारयामास। सुष्ठु उच्यते स च बन्धुर्च विपन्नानामापद उद्धरणक्षमः पुनश्च स्वार्थपरार्थयोर्मध्ये परार्थो हि विशिष्यते। प्रश्नोत्तर आलोचना आरम्भ करिवा। महिला किमर्थं कुत्र गतवती। महिला वस्त्र प्रक्षालनार्थं नदीतीरं गतवती। महिला नदीतीरं गत्वा किं कृतवती। महिला नदीतीरं गत्वा स्वस्य शिशुं पुत्रं समीपे स्थापयित्वा प्रक्षालनकार्ये व्यापृता अभवत्। जोगी कुत्र कीदृशः उपविष्टः। जोगी नदीतटे वटतरः अधः मुद्रितलोचनः ध्यानमग्नः उपविष्टः। कथं शिशुः जलमध्यं प्रविष्टः। कथं शिशुः जलमध्यं प्रविष्टः। शिशुः क्रीडन् जलमध्यं प्रविष्टः। नदीप्रवाहे शिशोः का दशा अभूत्। नदीप्रवाहे पतितः जलधारया प्रवाहितः शिशुः मरणोन्मुखः आसीत्। महिला स्वपुत्र रक्षार्थं किं कृतवती। महिला स्वपुत्र रक्षार्थं स्वस्य शिशुपुत्रस्य जीवनरक्षार्थम् आर्तस्वरेण जीवय जीवय इति उच्चैः शब्दं कृतवती। कथं जोगिनः ध्यानभङ्गः जातः। यदा स्वस्य शिशुपुत्रस्य जीवनरक्षार्थं महिला
जीवय जीवय इति उच्चैः शब्दं कृतवती तदा तेन शब्देन योगिनः ध्यानभङ्गः जातः। योगी कथं द्विधाग्रस्त आसीत्। योगी शिशुरक्षार्थं ध्यानभङ्गं करोति चेत् तस्य तपस्याभङ्गः भविष्यति। ध्यानमग्नं भवति चेत् शिशु मृत्युमुखे पतिष्यति। एवं स द्विधाग्रस्त अभवत्। योगी अन्ततः गत्वा किं कृतवान्। योगी अन्ततः गत्वा नदीमध्यं प्रविश्य शिशुम् उद्धारयामास। अत्र का नीतिशिक्षा लभ्यते। अत्र इयं नीतिशिक्षा लभ्यते सबन्धो जो विपन्नानाम् आपद उद्धरणक्षमः पुनश्च स्वार्थपरार्थयोर्मध्ये परार्थो हि विशिष्यते। परवर्ती अनुच्छेद। कस्मिंश्चित् वने शशकाः आसन्। ते अतीव कोमलाः दुर्बलाः च। तृणभक्षणाय यदा ते गच्छन्ति तदा महता भयेन आच्छन्नाः भवन्ति। कुक्कुराः शृगालः व्याघ्राः च आनन्देन तान् खादन्ति। सर्वदा ते जीवनभयेन शङ्काकुलाः आसन्। एकदा ते सर्वे सभायां मिलिताः। ते चिन्तां प्रकटितवन्तः यत् किमनेन जीवनेन येन प्रतिपदं भयं भवति। आत्मरक्षार्थं सर्वेषां प्राणिनां साधनानि सन्ति। हरिणस्य शृङ्गो, बिडालस्य नखाः, नकुलस्य दन्ताः, सर्पस्य विषं च सन्ति। विधाता अस्मान् प्रति अन्यायं कृतवान्। अस्माकं जीवनरक्षणस्य कः अपि उपायः न विहितः। अतः स्वजीवनविसर्जनं कुर्मः इति निश्चित्य ते जलाशयं प्रति अगच्छन्। जलाशयस्य तटदेशे केचन भेकाः उपविष्टाः। ते शशकान् दृष्ट्वा जलाशयमध्यं पतिताः। तद् विलोक्य एकः वृद्धः शशकः उक्तवान्, जीवनविसर्जनस्य नास्ति आवश्यकता। अस्मत् अपि जीवाः भयं कुर्वन्ति। अतः यत् जीवनं प्राप्तं तत् श्रेयसे एव। सीमिते अपि काले आनन्दः आस्वादनीयः इति तद्वचनम् आकर्ण्य सर्वे प्रस्थानं कृतवन्तः। अतः वक्तुं शक्यते आनन्दानुभवश्रेयान् क्रियमाणेऽपि जीवने। प्रश्नोत्तर आलोचना करिवा। शशकाः कीदृशाः आसन्। शशकाः कोमलाः दुर्बलाः च आसन्। जीवनं प्रति तेषां कथं भयम् आसीत्। यदा ते तृणभक्षणाय गच्छन्ति तदा महता भयेन आच्छन्नाः भवन्ति। के तान् खादन्ति। कुक्कुराः, शृगालः, व्याघ्राः च तान् आनन्देन खादन्ति। सभायां शशकाः कं निश्चयं कृतवन्तः। सभायां शशकाः स्वजीवनविसर्जनं कर्तुं निश्चयं कृतवन्तः। अन्येषां प्राणिनां कानि जीवनरक्षासाधनानि। अन्येषां प्राणिनाम् इमानि जीवनरक्षासाधनानि सन्ति यथा हरिणस्य शृङ्गो, बिडालस्य नखाः, नकुलस्य दन्ताः, सर्पस्य विषं च। शशकाः जीवनविसर्जनं कर्तुं कुत्र अगच्छन्। शशकाः जीवनविसर्जनं कर्तुं जलाशयं प्रति अगच्छन्। विधाता तान् प्रति किं कृतवान्। विधाता तान् प्रति अन्यायं कृतवान्। शशकाः कथं प्राणान् न त्यक्तवन्तः। शशका वृद्धशशकस्य परामर्शानुसारेण प्राणान् न त्यक्तवन्तः। वृद्धः शशक जीवनस्य विषये किम् उक्तम्। वृद्धशशकः जीवनस्य विषये इदम् उक्तम्, जीवनविसर्जनस्य नास्ति आवश्यकता। अस्मदपि जीवाः भयं कुर्वन्ति। अतः यत् जीवनं प्राप्तं तत् श्रेयसे एव। सीमिते अपि काले आनन्दः आस्वादनीयः। शेष प्रश्न। अस्य विषयस्य का नीतिशिक्षा। अस्य विषयस्य इयं नीतिशिक्षा आनन्दानुभवश्रेयान् क्रियमाणेऽपि जीवने। परवर्ती अनुच्छेद। जीवनस्य चत्वारः भागाः निर्धारिताः। ते यथा ब्रह्मचर्याश्रम, गृहस्थाश्रम, वानप्रस्थाश्रम, संन्यासाश्रम च। ब्रह्मचर्याश्रमस्य नामान्तरं छात्रजीवनम्। एतेषु भागेषु छात्रजीवनं गुरुत्वपूर्णं। तद् भवति जीवनस्य भित्तिभूमि। दृढं भित्तिभूमिं विना भवनं दुर्बलं भवति। तथैव दृढं छात्रजीवनं विना भाविजीवनं सफलं न भवति। विद्यार्जनं छात्रजीवनस्य तपस्या भवति।
विद्या मानविकतां निर्दिशति। श्रमेण विना विद्या न लभ्यते। अध्ययनं तपः। अध्ययनकाले सुखस्य चिन्तनं न करणीयम्। सुष्ठुक्तं सुखार्थिनो कुतो विद्या कुतो विद्यार्थिनः सुखम्। छात्रः न ग्रन्थकीटः भवेत्। विद्यार्जनेन सह छात्रः चरित्रनिर्माणमपि कुर्यात्। छात्रः महापुरुषाणां जीवनचरितानि पठेत्। तेषाम् आचरणेन उद्बुद्धः आदर्शमय जीवननिर्माणे व्रतं पालनीयम्। तपोबलेन छात्रस्य जीवनं सफलं दृढम्। परवर्ती समय ए अनुच्छेदर प्रश्नोत्तर आलोचना आरंभ करिबा। के जीवनस्य चत्वारः भागाः ब्रह्मचर्याश्रम, गृहस्थाश्रम, वानप्रस्थाश्रम, सन्न्यासाश्रमः च जीवनस्य चत्वारः भागाः। कस्य नामान्तरं छात्रजीवनम्? ब्रह्मचर्याश्रमस्य नामान्तरं छात्रजीवनम्। छात्रजीवनं कथं गुरुत्वपूर्णम्? ब्रह्मचर्य छात्रजीवनं कथं गुरुत्वपूर्णम्? यतः छात्रजीवनं स्य अन्य नाम ब्रह्मचर्याश्रमः, अतः तद् भवति जीवनस्य भित्तिभूमिः। यथा दृढं भित्तिभूमिं विना भवनं दुर्बलं भवति, तथैव दृढं छात्रजीवनं विना भावी जीवनं सफलं न भवति। छात्रजीवने विद्यार्जनस्य किं महत्त्वम् अस्ति? छात्रजीवने विद्यार्जनं महत्त्वपूर्णम् अस्ति। तत् विद्यार्जनं छात्रजीवनस्य तपस्या भवति। विद्या मानविकतां निर्दिशति। अध्ययनस्य किं महत्त्वं? तदर्थं किं करणीयम्? श्रमेण विना विद्या न लभ्यते। अध्ययनं छात्रजीवनस्य तपः भवति। अतः अध्ययनकाले सुखस्य चिन्तनं न करणीयम्। विद्यार्जन विषये अतः सुष्ठुक्तं सुखार्थिनो कुतो विद्या कुतो विद्यार्थिनः सुखम्। छात्रः कीदृशः न भवेत्? छात्रः ग्रन्थकीटः न भवेत्। आदर्श जीवन निर्माणाय छात्रेण किं करणीयम्? आदर्शमय जीवन निर्माणाय छात्रेण विद्यार्जनेन सह महापुरुषाणां चरितानि पठित्वा तेषाम् आचरणेन उद्बुद्धः स्वस्य चरित्रनिर्माणम् अपि कुर्यात् वा करणीयम्। अत्र का नीतिशिक्षा उपलभ्यते? अत्र इयं नीतिशिक्षा उपलभ्यते तपोबलेन छात्रस्य जीवनं सफलं दृढम्। परवर्ती अनुच्छेद। जीवने प्रतिपदं विज्ञानस्य उपयोगिता अनुभूयते। विज्ञानस्य चमत्कारं दृष्ट्वा वयं विस्मिताः। सर्वेषु क्षेत्रेषु विज्ञानस्य प्रयोगाः उपकाराः च दृश्यन्ते। विज्ञानबलेन विश्वम् एकनीडं भवति। व्योमयानेन स्वल्पकालमध्ये देशात् देशान्तरं गन्तुं पारयामः। सरितः, पर्वताः, सागराः, नभः च मनुष्याणां मध्ये सम्बन्धस्थापने प्रतिबन्धकं नोत्पादयन्ति। उपग्रहचित्रेण महाकाशस्य ग्रहाणां, नक्षत्राणां, पृथिव्याश्च अज्ञाततत्त्वानि ज्ञायन्ते। अन्तर्जालव्यवस्थया मुहूर्तं संयोगः स्थापितः भवति। विद्युतः उपयोगः बहुविधेषु क्षेत्रेषु जीवनं सुखमयं करोति। विज्ञानस्य उपयोगनिमित्तं शिल्पायतनानि स्थापितानि भवन्ति। तदर्थं कृषिक्षेत्राणां वनानां च उच्छेदः क्रियते। शिल्पायतननिर्गतैः दूषितैः पदार्थैः परिवेशः प्रदूषितः भवति। जले, स्थले, अन्तरिक्षे, वायुमण्डले च सर्वत्र प्रदूषणस्य दुष्प्रभावः अनुभूयते। जीवनं क्रमशः शङ्काग्रस्तं भवति। विज्ञानस्य समुन्नत्या सह परिवेशः सुरक्षितः भवति चेत् विश्वस्य सौन्दर्यं संरक्षितं स्यात्। न विज्ञानसमबन्धो जीवनस्य सुरक्षणे अयथार्थप्रयोगे तु विनाशको रिपु भवेत्। प्रश्नोत्तरालोचना करिबा। वयं कथं विस्मिताः? विज्ञानस्य चमत्कारं दृष्ट्वा वयं विस्मिताः। कथं विश्वम् एकनीडं भवति? विज्ञानबलेन विश्वम् एकनीडं भवति। मनुष्याणां सम्बन्धस्थापने के प्रतिबन्धकं नोत्पादयन्ति?
सरितः पर्वताः सागराः नभः च मनुष्याणां मध्ये सम्बन्धस्थापने प्रतिबन्धकं नोत्पादयन्ति। उपग्रहचित्रेण को लाभः भवति? उपग्रहचित्रेण महाकाशस्य ग्रहाणां नक्षत्राणां पृथिव्याश्च अज्ञाततत्त्वानि ज्ञायन्ते। अन्तर्जालव्यवस्थया को लाभः भवति? अन्तर्जालव्यवस्थया मुहूर्तं संयोगः स्थापितः भवति। विद्युतः उपयोगः किं करोति? विद्युतः उपयोगः बहुविधेषु क्षेत्रेषु जीवनं सुखमयं करोति। शिल्पायतनानि कथं स्थापितानि भवन्ति? विज्ञानस्य उपयोगनिमित्तं शिल्पायतनानि स्थापितानि भवन्ति। कथं परिवेशः प्रदूषितः भवति? शिल्पायतन निर्गतैः दूषितैः पदार्थैः परिवेशः प्रदूषितः भवति। कथं विश्वस्य सौन्दर्यं सुरक्षितं स्यात्? यदि विज्ञानस्य समुन्नत्या सह परिवेशः सुरक्षितः भवति, ततः विश्वस्य सौन्दर्यं संरक्षितं स्यात्। अत्र का नीतिशिक्षा प्राप्यते? अत्र इयं नीतिशिक्षा प्राप्यते न विज्ञानसमबन्धुर् जीवनस्य सुरक्षणे अयथार्थ प्रयोगे तु विनाशको रिपो भवेत्। शेष अनुच्छेद पठन करिनवा। शरीरस्य सुरक्षार्थं करौ चरणौ नयने कर्णौ मुखम् अन्ये च अवयवाः उपकारं साधयन्ति। तेषां यत्नेन शरीरं पुष्टिं प्राप्नोति। एकदा स्वस्य गौरवप्रदर्शनार्थं ते विवादं कृतवन्तः। पादाभ्यां विना कोऽपि पदमपि चलितुं न प्रभवति। नयने विना न किञ्चित् दृश्यते। नासिकां विना श्वासक्रिया न भवति। कर्णाभ्यां विना शब्दश्रवणं न सम्भवति। कराभ्यां विना कार्यसम्पादनं दुष्करं। तत्र विवादकाले मुखेन उक्तं विवादेन अलम्। सर्वे अवयवाः स्वस्वकार्याणि कुर्वन्ति। एकं तु अङ्गं सर्वेषाम् अङ्गानां यत्नेन पुष्टं भवति, स्वयं न किञ्चित् करोति। ततः शरीरस्य भारं वर्धयति। अतएव तस्य उदरस्य कृते आहारं न दास्यामः। एवम् आहारं विना पञ्चशः दिवसाः व्यतीताः। सर्वे अवयवाः क्रमशः दुर्बलाः असमर्थाश्च जाताः। उदरस्य महत्त्वं तैः साक्षात् अनुभूतम्। उदरं सदैव कर्मतत्परं। सर्वेषाम् अङ्गानां सहयोगेन उदरम् अन्नं प्राप्नोति। तेन पुष्टम् उदरं भुक्तस्य अन्नस्य पाकेन रसनिर्माणं कृत्वा सर्वेषु अङ्गेषु शक्तिं सञ्चारयति। एवम् उदरस्य महत्त्वम् अनुभूय सर्वे अवयवाः आत्मश्लाघं परित्यज्य स्वस्वकर्मसु पूर्ववत् व्यापृताः अभवत्। अतः कथ्यते असंहता विनश्यन्ति, समेधिता सुसंहता। प्रश्नोत्तर आलोचना करिवा। केषां यत्नेन शरीरं पुष्टिं प्राप्नोति? शरीरस्य सर्वेषाम् अङ्गानां यत्नेन शरीरं पुष्टिं प्राप्नोति। कथम् अवयवाः विवादं कृतवन्तः? स्वस्वगौरवप्रदर्शनार्थम् एकदा सर्वे अवयवाः विवादं कृतवन्तः। शरीरस्य अङ्गानां कानि कार्याणि? शरीरस्य अङ्गानाम् इमानि कार्याणि यथा पदयोः चलनं, नयनयोः दर्शनं, नासिकायाः श्वासक्रिया, कर्णयोः शब्दश्रवणं, करयोः कार्यसम्पादनं च। नासिकया कः उपकारः भवति? नासिकयाः जीवस्य श्वासक्रिया भवति। विवादकाले मुखेन किम् उक्तं? विवादकाले मुखेन उक्तं विवादेन अलम्। सर्वे अवयवाः स्वस्वकार्याणि कुर्वन्ति। एकं तु अङ्गं सर्वेषाम् अङ्गानां यत्नेन पुष्टं भवति, स्वयं न किञ्चित् करोति। तत् शरीरस्य भारं वर्धयति। अतएव तस्य उदरस्य कृते आहारं न दास्यामः। आहारं विना किम् अभूत्? आहारं विना यदा पञ्चशः दिवसाः व्यतीता, तदा सर्वे अवयवाः क्रमशः दुर्बलाः असमर्थाश्च जाताः। आहारं विना
कति दिवसाः व्यतीता आहारं विना पंचशः दिवसाः व्यतीताः अंगेषु उदरं कथं शक्तिं सञ्चारयति सर्वेषाम् अङ्गानां सहयोगेन उदरं यत् अन्नं प्राप्नोति तेन पुष्टम् उदरं भुक्तस्य अन्नस्य पाकेन रसनिर्माणं कृत्वा सर्वेषु अंगेषु शक्तिं सञ्चारयति उदरस्य महत्त्वं ज्ञात्वा अवयवाः किं कृतवन्तः उदरस्य महत्त्वं ज्ञात्वा सर्वे अवयवाः आत्मश्लाघं परित्यज्य स्वस्वकर्मसु पूर्ववत् व्यापृताः अभवन् अत्र विषये का नीतिशिक्षा लभ्यते अत्र विषये इयं नीतिशिक्षा लभ्यते असंहता विनश्यन्ति समेधिता सुसंहता एथिला प्रथम वर्षरे एमएल संस्कृत थिबा 8 गोटी अनुच्छेदर पठन और प्रश्नोत्तर आलोचना एई चैनल तरफरु प्रति अनुच्छेदर फरक फरक बा भिन्न भिन्न भावरे एपिसोड गुडी करे गोटे गोटे अनुच्छेदर आलोचना हुई प्रश्नोत्तर आलोचना पूर्व करा जाइछि यह परीक्षा उपयोगी मन करी एकत्र 8 गोटी अनुच्छेदर आलोचना और पठन कर दिया गला परीक्षा समय यही एपिसोड को शुणिले ध्यानपूर्वक तुम परीक्षा रे तुम्हें सफल हो पारिबो यह ही चैनल रो कामना एतिके एई एपिसोड संगला धन्यवाद।